श्रीभगवानुवाच मय्यावेश्य मनो ये मान् नित्ययुक्ता उपासते श्रद्धया परयोपेतास् ते मे युक्ततमा मताः श्री कलविशा कि श्री భగవానువా చ మహా ప్రాణక్షుముబ్భ భగవానువా చ చివరిలో రస్వము శ్రీ భగవానువా చ మయ్యా వేష్య మయ్యా వేష్య వే పగ్గన కాలవిశాఖి యావత్తు వేష్య मैया वेश्यमनो मनो ये मान् मनो ये यातो ये मान् अनुस्वर्म उच्चारण मैया वेश्यमनो मनो ये मान् नित्ययुक्ता नित्ययुक्ता उपासते उपासते

श्वास विसर्ग उच्चारण स उच्चारण श्रद्धया परयोपेतास तेमे रंडु दीर्घमलो तेमे युक्ततमा मताहा युक्ततमा युक्ततमा मताहा तेमे युक तमा मताः पूर्तिश्लोकम् श्रीभगवानुवाच मय्यावेश्य ये मान् नित्ययुक्ता उपासते श्रद्धया परयोपेतास् ते मे युक्ततमा